ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं
वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ
सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये
श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं
वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ
सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये
श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथं अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं
वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये ॐ सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये